जय माता दी, जुहार। Hello friends, good morning, welcome to Simply Shraddha vlog. Jay Shrikrishna. ଏଟା ହଉଛେ ଜନ୍ମାଷ୍ଟମୀ ଦିନର ଭିଡ଼ିଓ। ଦ୍ୱିପହରେ ବର୍ଷା ଟିକେ ହେଲା ଆମର ଇନ। ଜନ୍ମାଷ୍ଟମୀ ଦିନ ରାତିରେ ଆମେ ଯାଇଥିଲୁ ରାଧାକୃଷ୍ଣ ମନ୍ଦିର। ମନ୍ଦିରର ମୁଇଁ ଯେନ୍ ଭିଡ଼ିଓ ବନେଇଛେ, ସେଥିରେ ମୁଇଁ ଭଏସ୍ ଓଭର୍ ନେଇ ଦି କି କୌଣସି ପ୍ରକାର ମ୍ୟୁଜିକ୍ ଆଡ଼୍ ନେଇ କରି। ଆଉ ଯେହେତୁ ସେଦିନ ଜନ୍ମାଷ୍ଟମୀ ଥିଲା, ମୁଇଁ ଶ୍ରୀ ବିଷ୍ଣୁ ସହସ୍ର ନାମ ପାଠ କରିଛେ, ତ ସେଟା ମୁଇଁ ଇନ ଆଡ଼୍ କରିଦେଇଛେ। ସହସ୍ରଟା ନା ପଢ଼ଲା ବେଲକେ ଭିଡ଼ିଓ ତ ଟିକେ ଲମ୍ବା ହେବା ଏକା। ତଥାପି ମୁଇଁ ମୋର୍ ଭଏସ୍କେ ଟିକେ ଫାଷ୍ଟ କରିଦେଇଛେ। ଆଶା କରୁଛେ ଭିଡ଼ିଓଟା ସମସ୍ତଙ୍କୁ ଭଲ ଲାଗ୍ବା। ତ ଚାଲୁନ୍, ଭଗବାନ ଶ୍ରୀ ବିଷ୍ଣୁଙ୍କର ସହସ୍ର ନାମ ଶୁନ୍ମା। ॐ श्रीमहालक्ष्मीनारायणाय नमो नमः। ॐ श्रीविष्णुसहस्रनाम। भीष्म उवाच। ॐ विश्वं विष्णु वषट्करो भूतभव्य भवेत् प्रभु, भूतकुभूत भुवावो भूतात्मा भूतभावनः, भूतात्मा परमात्मा च भक्तानां परमागतिः, अव्ययः पुरुषः साक्षी क्षेत्रज्ञो च क्षर एव च, योगायोगविन्दां नेत्रप्रधानपुरुमेश्वरः, नरसिंह वपुः श्रीमान् केशव पुरुषोत्तमः, सर्व सर्व शिवहस्ताणु भूतादिविनि भव्ययः, सम्भवो भावनो भर्ता प्रभजः प्रभुरीश्वर, स्वयम्भू शम्भुरादित्यः पुष्कराख्यो महात्मना, अनादिनिधनो धाता विधाता धातु कुभम, अप्रमेयो हृषिकेशः पद्मनाभो मर प्रभुः, विश्वकर्मा मनुस्तुष्टा स्तविष्टः स्तविरो ध्रुवः, अग्राह्यः शाश्वतः कृष्णो लोभिताक्ष प्रदर्दनः, प्रभुतस्ति ककुर्धाम पवित्रं मङ्गलं परम, ईशानिः प्राणनः प्राणो ज्येष्ठः श्रेयः प्रजापतिः, हरण्य गर्भो भूगर्भो माधवो मधुसूदन, ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः, अनुभमो दुराधक्षः कृतज्ञं कृतिरात्मावान्, सुरेशः शरणं शर्मा विश्वरेताः प्रजाइवः, अहः व्याळः प्रत्यय सर्वदर्शनः, अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वाविरच्युतः, वृषाळपिरमेयात्मा सर्वयोगविनिष्कृतः, वस्तुर्वस्तु मनाः सत्यः समात्मा संमितः समः, अमोघः पण्डुरिकाख्यो वृक्षकर्मा वृषाकृति, रुद्रः बहुशिरा बहुर्विश्वयोनिः सुविश्रवः, अमृतः शाश्वतः सर्वरारोह महातपः, सर्वगः सर्वविभानुर्विश्वक्सेनो जनार्दनः, बोधो वेद निदव्याङ्गो वेदाङ्गे वेदवित् कवि, लोकाध्यक्ष सराध्यक्षो धर्माध्यक्ष कृताकृतः, चतुरात्मा चतुर्बृह चतुर्द्रष्ट चतुर्भुजः, भार्यष्णु भोजनं भोक्ता सहिष्णु जगदार्दिजः, अनघो विजयो जेरा विश्वजोनि पुनर्वसः, उपेन्द्र वामनः प्रास्वर मोघशुचिरुर्जितः, अतीन्द्रः सङ्ग्रहः सर्वोद्धृतात्मा नियमो यमः, वेद्यो वेद्य सदा योगी विरहा माधवो मधुः, अतन्द्रियो महामायो महासाहो महाबलः, महाबुद्धि महावीर्यो महाशक्ति महार्मराव्युतिः, अनिर्देश्य वय श्रीमान् मेयात्मा नहाद्रिधुक् महेश्वासो महिर्भर्ता श्रीनिवासः शताङ्गतिः, अनिरुद्धः सरुनन्द गोविन्दा गोविन्दाङ्पतिः, मरीचिर्वामनो हिंसः सुपर्णो भुजगोत्तमः, हिरण्यनारः सुतताः पद्मनाभः प्रजापतिः, अमृत्यु सर्वदृक् सिंहः सन्धाता सन्धिमान् स्थिरः, अजो दुर्मक्षण सस्ता विश्रुतात्मा सुराहिता, गुरु गुरुतमो धाम सत्यः सत्यपराक्रमः, पुरुषोन्निमीपः सुग्नि वाचस्पति रुधिरधिः, अग्रणी र्गामणा श्रीमान् ध्यायो नेता सम्यरणः, सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्, अवर्तनो निवृतात्मा संवृतः सकप्रमवर्वनः, अहसंवर्तको वह्नि रलितो धरणीधरः, सुप्रसादः प्रसन्नात्मा विश्वस्वरा विश्वभृगद्दरु, सत्कर्ता सत्कृतः साधुर्जह्नु नारायणो नरः, असङ्ख्ययो प्रमेयात्मा विशिष्ट शिष्टकुच्छुभिः, सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धः साधनः, वृक्षाहि वृक्षभो विष्णुवृक्षपर्वा वृक्षोदरः, वर्धनो वर्धमानश्च विदिक्तः श्रुतिसागरः, सुरजो दुर्धरो वाक्ची महेन्द्रो वसु तथा वसुः, नैकुरूपो ब्रुरद्रूपी विष्णुः प्रकाशनः, ओजस्तजो द्युतिधरः प्रकाशात्मा प्रतापनः, रुद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रश्चु भास्करद्युतिः, अमृता सुभवो भानुः शशिबिन्दुः सुरेश्वरः, औषधं जगतः मेतुः सत्यधर्मपराक्रमः, भूतभव्य भवनाथः पवनः पावनोन्नळः, कामः कामकृत् कान्तः कामः कामप्रदः प्रभुः, जुगादिकृत् जुगावर्ते नौकामाये महासनः, अदृशे व्यक्त रूपश्च सहस्र भवनन्तजत्। इष्टो विशिष्टः विशिष्टः शिखण्डी बबहुसो वृक्षः क्रोधः क्रोधः कृत्कर्ता विश्वबाहु महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवनृज अम्पाङ्निधिरधिष्ठानमम्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धैर्यो वरदो वायुवाहनः वासुदेव बृहभानो रादिदेवः पुरन्दरः अशोकस्तारण स्तारः सुरः शैरिर्ज नेश्वरः अनुकूलः सत्यवर्ती पद्मनिभेषण पद्मनाभो विदाख्य पद्मनाभः शरीरभृत् महर्धिर्चार्धो वृद्धात्मा महाख्यो गरुडध्वजः अतुल सरभोरिम समसज्ञ हरिर्हरि सर्वलक्षण लक्षणो लक्ष्मीवान् समितज्ञय विरसो विसरो रोहितो मार्गो हेतुर्दामोदर सह मरधरो महाभागो वेगवानुमितासनः उद्भवः क्षोभणो देवः श्रीगर्भ परमेश्वरः करणं करणं कर्ता विकर्ता गहनो गह व्यवसायो व्यवस्थान संस्थानः स्थान बोध्रुवः परर्धि परमस्पष्टस्तुष्टः पुष्टः शुभेषणः रामो विरामो निरात्ये मार्गनेय नयोनयः विरह शक्तिः मतां श्रेष्ठे धर्मो विदुत्तमः वैकुण्ठ पुरुषः प्राणः प्राणव पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरमुख्यजः ऋतुः सुदर्शन कालः परमेष्टि परिग्रहः उग्रः संवत्सरो वक्षो विश्रामो विश्वदक्षिण निस्तारस्तावरस्ताणु प्रगाणं मितमव्ययम् अर्थो निर्थो महाकाशो महाभागो महाधनः अनिर्वर्णः स्तविष्टो भूधर्म जुपो महासुखः नक्षत्रनेशि नक्षत्री क्षमः क्षोमः समीहनः यज्ञ इज्यो महेज्यश्चि क्रतुसङ्क्रं शताङ्गतिः सर्वदर्श विमुक्तात्मा सर्वज्ञ ज्ञान मृत्तमं सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृद् मनोहर जितक्रोधो वीरबाहुर्विदारुण स्थापनः स्ववसो व्यापी नैकात्मा नैक कर्मकृत वस्तरो वस्तवोळस्ति रत्नगर्भो धनेश्वर धर्मगव धर्मकुधर्मी सद्गत्क्षर मक्षरम् अभिज्ञता सहस्र सुर्विधाता कृतलक्षणः गभस्ति नेमि सत्त्वस्त सिंहोभूत महेश्वरः आदिदेवो महादेवो देवेशो देवोद्भुद्गुरु उडरो गोपति गोप्ता ज्ञानगम्य पुरातनः शरीरभूत भुक्तोक्त कपीन्द्रो भूरि दक्षिणः सेमोपमृतपः सोमः पुरुजित् पुरुषोत्तम विनिजो जय विनयो जय सत्यसन्धे दशाहः सत्त्व सम्पत्ति जीव विनयता साक्षी मुकुन्दो मित विक्रमः अम्भो निरन्तननात्मा महोदधि शयोऽन्तकः अजो महार्ह स्वभावो जितामित्र प्रमोदन आनन्दो नन्दनो नन्दः सत्यधर्म त्रिविकम् महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपद स्विदष्टाध्यक्षो महाशृङ्गकृतान्त कृत महावरोहा गोविन्द सुरेशः कनकाङ्गनी गृहो गभीरो गहनो गुप्तश्चक्र गदाधरः वेधाः सङ्गोजितः कृष्णो दृढः सङ्कर्षणेच्युतः वरुणो वारुणो वृक्षः पुष्कराख्यो महात्मन भगवान् भगवानन्दी वनमाळी हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णु गतिः सप्तमः सुधन्वा खञ्जपजीर्षुदारुण द्रविणपदः दिवस्पुक् सर्वदृग् व्यासो वचस्पति जोनिकः त्रिसीमा समगा साम निर्वाणं खे भिक्षजं भिक्षन् सन्न्यासकृतमः शान्तो निष्ठा शान्तिः परायण शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुबळेश्वरः गोहितो गोपति गुप्ता वृक्षभासो वृक्षप्रियः अनिर्वर्त निवृत्तात्मा संक्षिप्ता खेतकृत् शिवः श्रीवत्स्य वक्ष श्रीवास श्रीपति श्रीमतीश्वरः श्रीदः श्रीसः श्रीनिवास श्रीनिधि श्रीविभाविनः श्रीधर श्रीकरः श्रेयः श्रीमान् लोक त्रयाश्रयः स्वक्षय स्वज्ञ सतीनन्दो नन्दी ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्ति श्रीन्न संशय भविर्नः सर्वतः चक्षुरनिश शाश्वतस्थिरः भ्रूणयो भूक्षणो भूतिर्विशोकः शोकनाशनः अर्चिस्मार्मर्चितः कुम्भो विशुद्धात्मी विशोधनी अनिरुद्धोर्प्रतिरथः प्रद्युम्नमित विक्रम कालनेमि निहाविरः शौरिः सुरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशव केशिहा हरिः कामदेवः कामपालः कामाकान्तः कृताममः अनिर्देश्य वपु विष्णु वीरोऽनन्तो धनञ्जयः ब्राह्मण्य ब्रह्मकुद ब्रह्मा ब्रह्म ब्रह्मादिवर्धिनः ब्रह्मविद् ब्रह्मणो ब्रह्मा ब्रह्मज्ञ ब्राह्मणप्रिय महाक्रमो महाक्रमी महातेजो महारोगः महाक्रतु महायज्ञ महायज्ञो महाहविः स्तव्यास्तवप्रिय स्तोत्रं स्तुतिः स्तोतः रणप्रियः पूर्णं पुरयिता पुण्य पुण्य कीर्तिरमनामयः मनोजदस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वसुदेवो वसुर्वसुमनो हरिः। सद्गति सत्ततिः सता सद्भूतिः सत्परायणः सुरसेनो जदुश्रेष्ठो सन्नवासः सुजासनः भूतवासो वासुदेव सर्वा सुविलयो नलः दर्पहा दर्पदो दृप्तो दुर्धराथोपराजित विश्वमूर्तिर्महामूर्ति दीप्तमूर्तिमान् अनेकमूर्तिरव्यक्त शतमूर्ति शताननः एकोनेकः सर्वः किहि किहि यत् सत्पदमन्नुत्त लोकबन्धुर्लोकनाथो माधवो भक्तवत्सल सुवर्णवर्णो हेमाङ्गो वराङ्गश्च क्षदनाङ्गदी विरहाविषमः शून्यो धृता शरीर चचश्चलः अमानिमा नदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेध जोधन्या सत्यमेध धराधरः तेजवृक्षो द्योतिधरः सर्वशस्त्र भूताम्बर प्रग्रहो निग्रहो व्यग्रो नैकशृङ्ग गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्गृहश्चतुर्गति चतुरात्माश्चतुर्भावश्चतुर्वेद विवेकपात समवर्तो निवृतात्मा दुर्जय दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो बुरावासो दुरारिहा शुभाङ्गो लोकसारङ्ग सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागम उद्धवः सुन्दरः सुन्दो रत्ननाभः सुलोचना अर्के वाससनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षेभिः सर्ववागीश्वरेश्वरः महाज्ञादो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पुनर्न्यः पावनो नीला अमृतांसे मृत वपुःस्त्रर्वर्ग्यः सर्वतोमुखः सुलभः सुव्रतः सिद्धः सत्जित् शत्रुतापनः नागार्धो दुम्भरोऽस्वत् अश्वतत्थ स्वाणुरन्ध्र न सुवनः सहस्रर्जि सप्तजिह्न सहस्रर्जि सप्तजिह्व सप्तेधा सप्तवाहनः अमूर्तरनघो चिन्तोभय कुभनाशनय अणुर्बृहत् शृणः स्थूलः गुण भूर्निगृण महान् अधुतः स्वधतः स्वास्थ्यः प्राग वंशो वंशवर्धन गरभृत् कृथितो जोगी जोगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्शोवाय वाहनः धनुर्धरो धनुर्वेदो दण्डो दमयता दमः अपरार्कात् सर्वसहो नियता नियमो यमः सत्त्ववान् सात्विकः सस्यः धर्मपरायणः अभिप्राय प्रिया होर्हे प्रायकृत कृति अभिप्राय प्रिया होर्हे प्रायकृत प्रीतिवर्धनः वहाय सगतिर्ज्योतिषुरुचिर्हुत भुग् विभुः रविर्विरोचनः सूर्य सविता रविलोचनः अनन्तो हतु भुक भुक्ता सुखदो नैकजोग्रकः अनिर्वर्ण सदा मर्षि लोकाधिष्ठा मद्भुतः सनातनः तमः कपिलः कपिरप्ययः स्वस्तिदः स्वस्तिकृत् स्वस्तिभुक् स्वस्ति दक्षिणः अरुद्रकुण्डली चक्री विक्रम्युर्जितः शासनः सद्धातिगः सद्धसः शरीरः सर्वरीकरः अक्रूरपेशेळा वक्षो दक्षिणः क्षमिणं चिद्वत्तमो वितभयः पुण्यश्रवणकीर्तन उभाणगो दुष्कृतिहा पुण्योः दुःस्वप्नानाशनः विरहारक्षणः सन्तो जीवनः पर्यवस्थितं अनन्तरूपोऽनन्त सृजित मनुर्भयापः चतुरस्त्रो गभीरात्मा विदिशो व्याधिः सोदिशः अनादिभूर्भुवो लक्ष्मीः सुवीरो शुचिराङ्गदः जनको जन्मार्दिभिः मो भीम पराक्रमः आधार निलयो धाता पुष्पहासः पजागरः ऊर्धरः सप्तधाचारः प्राणतः प्रणवपणः प्रणामं प्राणनिलयः प्राणभृत् प्राणजीवन तत्त्वं तत्त्वविदोळात्मा जन्म मृत्युजरातिगः भूभुवः स्वस्तरुस्तारः सविता प्रतितामह यज्ञो यज्ञपतिर्जर्ज्वा यज्ञज्ञो यज्ञवाहनः यज्ञभूद यज्ञक्रुद्ध यज्ञ यज्ञभृगु यज्ञसाधन यज्ञयन्त्रकृद् यज्ञगृह्य मन्त्र यज्ञत्रकृद् यज्ञगृह्य मन्म मन्माद एव च आत्मयोनिः स्वयं जातो वैशानः समगायन देवकीनन्दनः स्रष्टा क्षतिशः पापनाशनः शङ्खभ्रुनन्दकी चक्री सार्ङ्गधन्व गदाधरः रथाङ्गपाणि रक्षोभेः सर्वप्रहराणायुधः इति श्रीसहस्रनाम स्तोत्र समाप्तम्। जय श्री कृष्ण, जय राधे राधे।